आज मैंने आप सभी के लिए एक प्रश्न रखा है। यस्य एक नियम ऐसे नहीं, किंतु सभी का जो आग्रह था संस्कृत संभाषण का अभ्यास नहीं होता है, तो तदर्थं कश्चन उपायः चिन्तितः अस्ति। अहमेकं प्रश्नं पृच्छामि। यथाशक्यं सर्वे संस्कृतेन उत्तरं वदामः। यस्, इट्स् फाइन्। आम्। और यावत् शक्यं संस्कृतेन वदामः। जहाँ पे पॉसिबल नहीं है तो हिंदी या इंग्लिश का हम प्रयोग करेंगे। यस। प्रयत्नं कुर्मः। तो हाँ, प्रयत्नं कुर्मः तदेव। सो प्रश्नः एवमस्ति यत् संस्कृतस्य सद्यः नाम वयं वदामः वर्ल्ड इज गेटिंग मॉडर्नाइज्ड और टेक्नोलॉजी इत्यादि सर्वम् अत्यन्तं प्रगतं जायमानमस्ति। तर्हि संस्कृतस्य आवश्यकता का? संस्कृतम् आवश्यकं वा? यदि आवश्यकं तर्हि किमर्थम्? एतस्मिन् विषये किञ्चित् दृष्टिक्षेपं कुर्मः। स्वमतं वदामः। यस्, why Sanskrit is important, why we should learn, or why we should promote others to learn Sanskrit. संस्कृत संभाषणस्य आग्रहः किमर्थम्? Just feel free to talk. You all can switch on the video also. अभी वीडियो सभी का ऑफ है, तो आई थिंक यस। नमस्ते जयश्री जी। नमस्ते महोदय। नमस्ते। सो अद्यतन चर्चायाः विषयः अस्ति। आज का जो चर्चा का विषय है वो ऐसे है कि why संस्कृत इज इम्पोर्टेंट और why we should promote संस्कृत एवरीवेयर। संस्कृत संभाषणस्य च आग्रहः किमर्थम् इति विषये चर्चा अस्ति। स्व अभिप्रायं स्वमतम् अत्र वदामः, मुक्ततया वदामः। एंड एज वी डिस्कस इन द लास्ट सेशन, संस्कृत में संभाषण करने का अवसर नहीं मिलता है, या फिर अगर हम संस्कृत में संभाषण करते भी है तो संभवतः ऐसे होता है कि अगर वहां पे हम कुछ त्रुटियां करते हैं, वी मेक सम मिस्टेक, तो वो करेक्ट कौन करेगा, पे कौन मार्गदर्शन करेगा? सो यहाँ पे हम चर्चा भी करेंगे। एक कहीं पे गलत होता है तो करेक्ट दैट आल्सो। सो कह वदति, मुक्ततया वदन्तु, चिंता नास्ति। बस एक साथ अहम सभी लोग अनम्यूट करके मत बोलिए, दैट्स अहम वदामि वा? इट जी। यदि शक्यं तर्हि कृपया सर्वे वीडियो अपि चालयन्तु। आई कैन सी क्रिस्टोफर महोदय। यस, मंगलाजी अल्सो, जयश्री जी, धन्यवादाः। संस्कृतभाषा परिपूर्णा भाषा अस्ति। ऐ मीन् पर्फेक्ट् लैंग्वेज। पर्फेक्ट् कृते कः शब्दः अस्ति? शास्त्रीय इति वक्तुं शक्यते। शास्त्रदृष्ट्या परिपूर्णा भाषा। कथम् इत्यपि वदतु। केवलं संस्कृतं देवभाषा अस्ति, संस्कृतं सर्वासां भाषाणां जननी अस्ति, ऐसे जो हम हर जगह पे सुनते हैं, उतना नहीं। तस्य किंचित विस्तृतं वदामः तद्विषये। दोनों है, मतलब हम संस्कृत का महत्व क्या है वो भी जान लेंगे, अलोंग विद दैट हमारा जो संभाषण का अभ्यास है वो भी हो जाएगा। यस। ओके, उषा जी, उषा अय्यर। नमस्ते। संस्कृत किञ्चित् अहं वक्तुं शक्नोमि संस्कृतेन, परन्तु दोषम् अस्ति चेत् क्षमा। न, क्षमा न, अभ्यासार्थमेव कुर्मः। अतः क्षमा इति न, करोतु दोषं, चिन्ता नास्ति। This is the platform where we can make multiple mistakes. उसी के लिए तो हम मिलते हैं। वयं वेदं गृहे पठति, सर्वदा वेद अभ्यासं करोति। अनन्तरं पूजा कर्तुं समये
अर्चना सर्वं संस्कृत अक्षरम् एव, संस्कृतपदम् एव। संस्कृतं जानाति चेत् एकम् एकम् अर्थं ज्ञात्वा वयम् अर्चनं कर्तुं समये सन्तोषम् आगच्छति। विना अर्थं न जानाति प्रकृति नमः विकृति एतत् एव वदति, परन्तु संस्कृतं जानाति चेत् एकैकपदस्य अर्थं ज्ञात्वा अनुभवं श्लाघनं कृत्वा पूजा कर्तुं समये एक सन्तोषम् आगच्छति इति मम चिन्तनम्। सम्यक्। सो तस्याः चिन्तनं यदा वयं पूजा इत्यादिकं पूजापाठं वा कुर्मः तदानीम् अर्थम् अवगच्छामश्चेत् तस्य इतोपि तस्मात् आनन्दः भवति इति। उषाजी सम्यक्तया भाषणं कृतवती। तत्र केवलं वयं करोति स्थाने कुर्मः इति। कुर्मः, वयं पूजां कुर्मः। पूजां कुर्मः। अग्रे कः वदति? अन्ये अपि वदन्तु। अहं कानि वा? इन्द्राजी वदतु। मम मन्ये इति भाषा कोऽपि वक्तुं शक्नोति, परन्तु नव भाषा पठितुं शक्नोमि, वक्तुं शक्नोमि, भाषया वक्तुं शक्नोमि इति अस्माकं कठिन अस्ति। नवभाषा पठितुं, नवभाषाया वक्तुं भाषातज्ञ भाषाकारक जनानां क्या बोले, उनके साथ भाष्यकारः सः वयं भाषणं करोमि इति इच्छा हृदये भविष्यति इति कारणं अहं संस्कृतभाषा ज्ञातुम् इच्छामि। नाम नवीनभाषाः यदि पठनीयाः चेत् संस्कृतम् आवश्यकं। नाम संस्कृतज्ञानं यदि भवति तर्हि नवीनभाषा ज्ञानं शीघ्रं भवति इति आहत्य आशयः तस्य। सम्यक्। अन्यः कोऽपि वदति? वक्तुम् इच्छति? अन्यथा अहं प्रश्नं किञ्चित् परिवर्तयामि अनन्तरम्। How do I say I am appearing for Pravesh exam in March? अहं प्रवेशस्य परीक्षां लिखामि। संस्कृतभाषायां बहवः शब्दाः सन्ति एकस्य अर्थकृते। नदी शब्द अस्ति, नदी कृते 20तम शब्दाः सन्ति। इतोपि बहवः मार्गः अस्ति, तस्य अर्थः त्वाल्यप् एकः अर्थ अस्ति। So many ways to put one single sentence. योग्यम्। अस्तु, अहं किञ्चित् प्रश्नं परिवर्तयामि अथवा तत्रैव किञ्चित् योजयामि। एतत्तु सर्वं यत् किमपि वयम् इदानीम् उक्तवन्तः, ये तो सब कुछ मतलब
स्वाध्याय का कारण क्या है? हम क्यों पढ़ रहे हैं? इसके बारे में हमने अभी जो कुछ भी बोला, राइट? मतलब भाषा ज्ञान के लिए हो या फिर शब्द संपत्ति बढ़ाने की दृष्टि से हो, किंतु हाउ वी कैन अट्रैक्ट द न्यू पीपल, especially youngsters. Like if we see most of the time संस्कृतस्य अभ्यासः साधारणतः वयसः 40-50 और आफ्टर रिटायरमेंट वयम् अभ्यासस्य आरम्भं कुर्मः, राइट? एकं लघु उदाहरणं वदामि। भगवद्गीता ये जो ग्रंथ है, मैं ग्रंथ ही कहूंगा क्योंकि उसमें बहुत बड़ा मतलब क्या बोल सकते हैं, अतुलनीय ऐसे जो संदेश दिया है, इस कारण मैं उसको एक ग्रंथ ही बोलूंगा, भले वो छोटी सी पुस्तक दिखती है। किंतु यदि वयं भगवद्गीतां पश्यामः, भगवद्गीतायाः अध्ययनं 90% people they start after retirement, right? Am I correct? अगर मैं बोलते समय कुछ मतलब गलत बोल रहा हूँ तो कृपया हस्तक्षेप कर सकते हो आप लोग, एवं समस्या नास्ति। सो एवम् अस्ति, भगवद्गीतायाः अध्ययनं तत्र विद्यमानं यत् तत्त्वज्ञानम् अस्ति तद् वयम् आफ्टर् रिटैर्मेण्ट् पश्यामः। अहम् एकेन उदाहरणेन स्पष्टीकरोमि। चिन्तयन्तु, गृहे किमपि नवीनं मशीनरी आगतम्, वेदर इट इज अ लैपटॉप और वॉशिंग मशीन, टीवी, कुछ भी हो, कोई एक नई वस्तु हम घर पे लाते हैं, तो बिफोर वी स्टार्ट एंड इमेजिन दैट यू आर द फर्स्ट कस्टमर टू बाय दैट प्रोडक्ट और किसी के पास नहीं है, फर्स्ट लॉन्च्ड प्रोडक्ट जिसने खरीदा है, डायरेक्टली वो उसका प्रयोग करेंगे या विल सी द मैनुअल और विल गेट द गाइडेंस from the expert of that company? What will Naturally, do? read the manual, seek the guidance. Exactly. And वयं भगवद्गीतां कदा पठामः? सम्पूर्णं जीवनं नाम मुख्यजीवनस्य भागः समाप्तः, रिटैर्मेण्ट् अभवत्, अनन्तरं भगवद्गीतायाः पठनस्य आरम्भः भवति। वास्तविकं भगवद्गीता एव अस्माकं जीवनस्य मैन्युअल् अस्ति। Sir, shall I interrupt? हाँ, यस, जयश्री जी। I had read Gita Rahasya during my graduation days. I have studied a little bit of Sanskrit because it was one subject in the school. But afterwards, it only helped me in understanding other languages. Like when someone speaks in Tamil or Telugu or Gujarati, I can make out different words because I have studied Sanskrit. Apart from this, there was not much use of Sanskrit. In fact, only English helped me through my career and my working life. So now, when I want to know the meaning of Mahabharata or Kumar Sambhav or any other old stotras or scriptures, for that I am learning Sanskrit. My kids find it a bit klishta. A lot. Yes. They say, "What's the use of studying the language?" Exactly. The same is my question. How we can inculcate this thought that the study of this language is very much important in youngsters at the younger age. How we can do that? Make it a May I campus interrupt? good school. Yes, Indraji wants to say something. Yeah, Indraji. आ, आ, मया एकं प्रश्न है। भवान् तरुण है, भवान् भवन्तं किम् आकर्षं कियत् कीयते संस्कृतपठनं कृते? पठना कर्तुं, हा, अस्तु। सो तस्याः प्रश्नः अस्ति, अहं तरुणः अस्मि,
सो अहं किमर्थम् आकृष्टः अभवम्? न केवलम् अहं, बहवः तथा सन्ति, ये तरुणाः सन्ति, तरुणवयसि एव संस्कृतपठनस्य आरम्भं कुर्वन्ति। सो तत्र कारणं नाम कदाचित् मम भाषाविषये रुचिः आसीत्, उत ये मया सह पठितवन्तः मित्राणि, ते अपि कदाचित् बाल्यावस्थायां केनचित् बोधितम्, एतत् पठतु, अग्रे जीवने बहु लाभदायकम् अस्ति। अतः वयं पठितवन्तः। कदाचित् अस्माभिः प्रश्नः न कृतः यत् किमर्थं पठामः, जो आजकल के बच्चे करते हैं, वाई। ये प्रश्न नहीं किया होगा, इसलिए एक बार उतर गए तो शुरू हो गया। आई लाइक द संस्कृत एज इन लैंग्वेज। तस्य व्याकरणं भवतु अथवा साहित्यं भवतु, तत्र विद्यमानं यत्किमपि अस्ति, सर्वस्य पठनेन महान् आनन्दः जातः। अहम् आनन्दम् अनुभवामि, अतः पठनस्य आरम्भं कृतवान्। बाय द वे, अत्र मया सह मान्यः सन्दीप मिश्र महोदयः अपि उपस्थितः अस्ति अद्य। नमो नमः, सर्वेभ्यः नमो नमः। अहं विषयं वदन् आसम्, अतः तस्य परिचयं न उक्तवान् मध्ये। सो नमो नमः। नमस्कारः। सो यत् कदाचित् भवन्तः पठितवन्तः स्युः IITB CSL, सेंट्रल फॉर संस्कृत लर्निंग, तत्र सन्दीप महोदयः बहूनि कार्याणि पश्यति, मुख्यकार्याणि केन्द्रस्य सह एव पश्यति। अद्य सः अपि कार्यक्रमः कथं भवति इति द्रष्टुं स्वयम् उपस्थितः अस्ति, मया सह उपस्थितः अस्ति। धन्यवादः। So how we can seek attention of the youngsters? What all the methods we can use so that they will get attracted towards the language? एतद् विषये कदापि चिन्तनं कृतवन्तः वा? कैसे कर सकते हैं, क्या किया जा सकता है? Yes, Usha ji wants to say. अहं एतत् कक्षा संस्कृतपठनं कोरोना समयतः आरम्भं कृतवती। कोरोना समये मम पौत्रः अपि गृहतः एव पठितवान्, सङ्गणकम् उपयोगिच्य पठितवान्। अहं वक्तुं समये किञ्चित् लघु कथा वदति। तस्मिन् समये सः मम समीपे एव उपविश्य अनन्तरं कक्षा अनन्तरम् एतत् कदा सिंहः कदा एव उक्तवती खलु, अहं जानामि, अद्य तमिळ् मध्ये वदतु, पूर्णकथा वदतु इति उक्तवान्। भवान् अवगतं वा इति अहं पृच्छति चेत् किञ्चित् किञ्चित् सिंहः आगच्छति, सिंहं वन्दतु, सिंहं कमिङ्ग्, एतत् एव उक्तवती खलु, अवगतम् इति। परन्तु कक्षायाम् उपविश्य किञ्चित् पठतु न पठितवन्तः, परन्तु मम समीपे कथा वक्तुं समये बहु इण्ट्रेस्ट् आगत्य उपविश्य श्रोतुम् इच्छति। एवं एवं लघुबालानां वयं रुचिवर्धनं कर्तुं शक्नुमः। शोभाजी किमपि वक्तुम् इच्छति? नमो नमः। जी नमस्ते। सर्वेषां कृते नमो नमः। अहं सैबदे निवसामि। चिन्मया मिशन् वासरे सार्ध 10 वादनातः सार्ध
एकादशवादनपर्यन्तं संस्कृतस्य श्लोकान् अहं वदामि बालानां कृते बहु सम्यक् अस्ति भो रिपीट करके मीन्स वो जो गाना मीन्स वो श्लोकान् उक्तवन्तः कथायां श्लोकानि कथायां ललितासहस्रनाम द्वितीया विभक्ति अस्ति तो सम्यक् मीन्स् गीतवन्तः फिर संख्या 1 2 3 4 5 विना राम राम देन 7 8 9 10 विना बोल की कृष्णः 15 रामः जैसे 100 तक हम लोग सिखाते थे अभी भी सिखा रही हूँ and then श्लोका अनुष्टुप् भगवद्गीतायाः श्लोकाः हम वदामि गायामि स्टूडेंट्स ऐसा रिपीट करके मीन्स वो गाते हैं एवं क्रीडा केवलमेव क्रीडामाध्यमेन क्रीडायां एवं क्रीडामाध्यमेन तत्र माध्यमेन संस्कृतभाषा हम प्रयत्नं करोमि वो जो सिखा रहे वो जल्दी सीखता है बच्चे ना दे आर वेरी क्यूरियस एंड इंटरेस्टिंग व्हाट एक्चुअली वी आर टीचिंग तो बच्चों को मीन सिखाना इजी है पर हमको संस्कृतं संस्कृतेन वक्तुं शक्यते चेत् बहु सम्यक् थैंक यू एवं नाम क्रीडामाध्यमेन संस्कृतं पाठयितुं शक्नुमः इति शोभा महोदया उक्तवती भिन्नभिन्नक्रीडाः यस्य साहाय्येन बालानां रुचिरुत्पादनं भवति तेन बालाः संस्कृतं पठितुं शक्नुवन्ति उत आकृष्टाः भवितुम् अर्हन्ति इति परंतु मूल प्रश्न तो यथावत है, क्यों सीखना है ये अभी भी उत्तर जो है वो नहीं आया है। कैसे सीखना है वो तो ठीक है। अभी के बच्चों का व्हाई इज द क्वेश्चन राइट ऑल द टाइम किमपि करोतु वदामश्चेत् व्हाई किमर्थं क्यों करना है इत्येव प्रश्नः भवति ज्ञानवर्धनाय so how we can convince people yes बच्चों को अगर सिखाना है इतना जरूरी है तो उनको एग्जाम रख के मार्क्स लेना है तब बच्चे पढ़ेंगे नहीं तो नहीं पढ़ेंगे योग्य किस कंपटीशन जैसे क्वेश्चन आंसर वाइज मीन्स हम लोग पूछ रहे हैं तो आफ्टर कंप्लीटिंग दैट दशका they will learn everything from that chapter. I think that's one of the methods to make them understand. Yes. Christopher ji wants to say something. आजकल के बच्चों में देखेंगे तो they want everything competitive. What is attracting their professionality, what is they are going to do in life, what is going to benefit them in their future is what they see and what they will go for. So as the Sanskrit, as a language, what opportunities does it give to those children as students? What is the foresight for them for life or their career building or their professionality should be highlighted through them to them. So once that catches them as to what is the benefit of learning Sanskrit, as to how it will progress in their professional lives, then you know that once this sets in their mind that there is something for them there that would take them ahead, not only through professionality, but also through their lives, and you would give them some values in life, that would attract them and that would take ahead our goal of teaching Sanskrit to the youth. So that is the question. Same was the question, how we can convince them. So what all the reasons we can tell them. Exactly what Christopher ji said.
100%. They are just looking forward to how it will, whatever they are doing, how it will help them in their career, how they can go ahead with whatever they are learning in their life in future. So how we can convince them, how we can tell them, or the importance of Sanskrit. By showing them career building activities in Sanskrit, as to if you learn Sanskrit to be in Sanskrit, or you're doing honors in Sanskrit, then what are the opportunities left, like teaching, or you can go abroad, where in Germany they are teaching in Sanskrit universities also. So basically those opportunities that could be highlighted to the students, and they are made aware of what Sanskrit can give them in their career. Yes. Is anyone else wants to say something about this? कोडिङ्ग् कृते अपि आवश्यकम् अस्ति संस्कृत कंप्यूटर मध्ये कंप्यूटर लैंग्वेज कुत्र भवति महोदय? कंप्यूटर मध्ये रिक्ता लैंग्वेज नास्ति न? अस्ति। रिक्ता नास्ति। कुत्र कुत्र भवति? कुत्र यूनिवर्सिटी मध्ये? अहं तु एतद् न इदानीं जानामि, पर्यन्तं परन्तु नास्ति। अहं पठितवती कुत्रचित् कोडिङ्ग् कृते आवश्यकम् अस्ति संस्कृत परफेक्ट लैंग्वेज अस्ति न, अतः हा, एतद्विषये लेखाः प्रसारिताः, तद्विषये कार्यं प्रचलति, किन्तु इदानीं पर्यन्तम् अद्य यावत् संस्कृतमाध्यमेन कोडिङ्ग् जातं नास्ति। अत्रैव अस्माकं समस्या भवति। कदाचित् वयं वदामः, किन्तु तत् नाम जनाः द्रष्टुं न शक्नुवन्ति तस्य प्रत्यक्षप्रमाणं। तेन भवन्ति यत् एतत्तु केवलं मिथ्यम् अथवा केवलं चिन्तनानि सन्ति। वास्तविकतायां कदाचित् भवेत् वा न वा, एवं प्रश्नाः विशेषतया अद्यतनीया पीढी अस्ति तान् पीडयति। अतः ते आकृष्टाः न भवन्ति इत्यपि कदाचित् यदा अहम् एवं यूनां मेलनानि करोमि, कदाचित् मिलामि, वार्तायां भवति, तदानीम् एतत् अनुभूतं यत् केवलं वदन्ति किन्तु तत् नास्ति एव, प्रत्यक्षं द्रष्टुं प्रमाणमेव नास्ति। अस्माकं पद्धतिः नाम जनरल् टेण्डेन्सी एवं भवति, एकं तु प्रत्यक्षप्रमाणम् आवश्यकम्, अन्यथा विश्वासं न कुर्मः। अहं तु न जानामि, परन्तु अहं कुत्रचित् वाट्सप् गणे पठितवती, अतः अहम् उक्तवती। हा, भवत्याः दोषः इति न वदामि, एतदेव नाम वयं वदामः चेत् तद् नास्ति इत्यपि अस्माभिः स्मर्तव्यम्, अतः उक्तवान्, तावदेव। भवत्याः दोषः इति न। धनोपार्जन जो है वो एक मुख्य कारण है किसी भी भाषा को सीखने का, और दूसरा है कम्युनिकेशन। इन्हीं दो कारणों से भाषाएं जो है वो प्रसारित होती हैं। ये मुख्य रूप से देखा गया है, जाना जाता है। जैसे कि धनोपार्जन के लिए अभी अंग्रेजी जो है वो उसको विश्व ने स्वीकार किया, परंतु यह पूर्ण रूप से सत्य नहीं है। अपनी भाषा के गौरव के लिए भी कई देश जो है वो आगे आए, और उन्होंने अपनी भाषाओं पर ही जो है वो स्वामित्व बना करके रखा। इंग्लिश को सेकेंडरी लैंग्वेज के रूप में जो है वो उपयोग किया। तीसरा जो महत्वपूर्ण पहलू है वो आता है ज्ञान का, कि संस्कृति का। क्यों? क्योंकि किसी भी भाषा के साथ जहाँ से वो जन्मी होती है, उसकी संस्कृति जो है वो उसके साथ जुड़ी रहती है। जैसे कि इंग्लिश के साथ जो है वो आप देखेंगे तो आपको ऐसे-ऐसे शब्द मिलेंगे जो भारतीय संस्कृति में नहीं होते हैं, नहीं दिखते हैं। तो बच्चों के लिए संस्कृत को पढ़ना इसलिए भी महत्वपूर्ण है कि वो अपनी संस्कृति को जानें, पहचानें और उसका अनुसरण करें। क्यों? क्योंकि वो ज्ञान प्रदान करता है, जीवन प्रदान करता है, जिससे आप अपने जीवन को सुदृढ़ कर सकते हैं। पैसा तो एक स्थान पर है। ये मुझे ऐसा लगता है कि मुख्य कारण है। ओके। शोभा जी। हाँ महोदय।
मुझे ऐसा लगता है एक फीलिंग ऑफ वननेस among the children, irrespective of caste, creed, sex. Different language speaking people are there in each and every corner of India. तो हर एक बच्चों के मन में एक ही लैंग्वेज, संस्कृत लैंग्वेज. Through that language, we have to talk one language, that is Sanskrit. That way we are one and the same. हम भारतीय है और हम वर्ल्ड वाइड मीन्स वी फील वन एंड द सेम. दैट आल्सो मीन्स आई थिंक यदि अहम मन्ये संस्कृत लैंग्वेज से हमको ये फीलिंग बढ़ाने के लिए एक उपाधि है संस्कृत लैंग्वेज. मुझे ऐसा लगता है. I don't know whether it is right or not. I unity in diversity, but here the language is the main. यस् योग्यमस्ति. नचिकेत् गुर्जर्जी किमपि वदति. नचिकेत् महोदय, तत् सन्देशे लिखितवान् तत्र मेसेज् मध्ये. कृपया सर्वेषां निमित्तं विवृणोति किम्? अस्तु, अन्यः कोऽपि वक्तुम् इच्छति? As this is saying is believing. So if you get people in professional life who have learned Sanskrit and benefited and today are in career profiles, so you can have you can have a talk, like a conference or a talk, an exhibition for them, where they relate to the students or the people who are learning Sanskrit, and they can guide them as to how they can benefit from learning the Sanskrit and move professionally in their lives. So what they see and what they hear will be actually a demo for them. Yes. अन्यः कोऽपि वक्तुम् इच्छति? When the youngsters have pride in their heritage, जब भी वो जानते हैं कि हमारे इतिहास में भी ऐसी कुछ चीजें हैं जो हमें बहुत प्राउड महसूस करती है, तो to know those stories they will learn Sanskrit. Yes. मैत्रेयी जी किमपि वक्तुम् इच्छति वा एतद्विषये? संस्कृतं तु बहुशः जनानां दैनन्दिनजीवने तु नास्ति. अतः दैनन्दिनजीवने तस्य किं प्रयोजनम् इति मम प्रश्नः. आवश्यकं वा? यदि तरुणाः युवानः सन्ति, तेषां दैनन्दिनजीवने वयं संस्कृतं कुत्र आनेतुं शक्नुमः? एतेनैव प्रश्नेन गोष्ठीमिदम् आरब्धः. सत्यं सत्यं. मम प्रायः तेनैव समापनं जायते अद्य इति अहं मन्ये. सत्यं. अस्तु. संस्कृतम् आनन्दार्थे संस्कृतमस्ति इति एकं दृष्टिकोनं स्वीकृत्य वयम् आकर्षयामः युवानम् अथवा ये तरुणाः सन्ति तेषां जीवने संस्कृतम् आकर्षकमस्ति अथवा आनन्दमयमस्ति. तर्हि पठन्तु न, आगच्छन्तु, आनन्दं स्वीकुर्वन्तु, अनन्तरम् इच्छन्ति चेत् पठन्तु. एवमेकं कर्तुं शक्यते. सम्यक्. सो अद्य अहम् एवं करोमि, नाम सूचयामि सर्वान्. गत अस्माकं याः सण्डे नैट् संस्कृत लैव् इत्यस्य मेलनानि यानि जातानि, तत्र तदानीम् अहं किमपि गृहकार्यम् इति न दत्तवान्, न उक्तवान्. किन्तु अद्य अहम् एकं सर्वेषां निमित्तं, दोस् हू आल् आर् प्रेजेण्ट् इन् द मीटिङ्ग्, I just would like to give you all one homework. If possible, please work on that. It will help us to take ahead Sanskrit towards the next generations. We can attract them at the young age or the correct age where they can learn the Sanskrit as in language, not just a subject. So what all the things we can do, just think of that, and the next Sunday we will, if you get any solution
अगर कुछ उस पे आप लोग विचार करके कुछ नए उपक्रमों के बारे में सोच सकते हो तो वी आर रेडी टू वेलकम दैट। एंड अगर ऐसे आप लोगों का साथ रहेगा तो आपके साथ ही सब मिलके हम कुछ अन्य नवीन उपक्रम की मतलब शुरुआत भी कर सकते हैं। इसलिए मैंने ये विषय रखा था, क्योंकि हर एक का विचार भिन्न होता है और उसी में से कुछ नई चीजों का जन्म होता है। सो that was the main thought of the question actually. So I think next Sunday we'll continue with this, not continue with discussion. If we get any solution, we'll discuss. Otherwise, we'll change the discussion topic. Yes. Oh, Nachiket ji प्राप्तः वा? नमस्ते महोदय। जी, नमस्कारः। भवान् बहिरस्ति इति कृत्वा मया पुनः न आहूतः। अधुना अहं गृहगतोऽस्ति। एवम्, एवं। हा, हा। जी। मन्मते बहवो युवानः, अधुना अहमपि युवा अस्मि। तर्हि मन्मते बहवो युवानः संस्कृतं पठितुं नेच्छन्ति च एतस्य कारणं च अस्ति यद् for many of them it's basically पूजा पाठस्य भाषा इति तैर् अभिज्ञातं, परन्तु एतद् this is wrong because like there are lots of things in Sanskrit such as the I'm really sorry, don't have that much practice of speaking in Sanskrit, so I just shift here and there. But one of the main issues is that they are not aware of the depth of Sanskrit language. Like we have many of the if we just include Ramayana, Mahabharata, there are lots of other things in. If we take Mahabharata itself, there are lots of other things. There's Astik Parva is there, then Nala Damayanti's story is there. There are lots of things which people don't know apart from the main story. And this is just about the Ramayana and Mahabharata. If we go into the Mahakavyas, be it Kumar Sambhav, be it Raghuvamsha, or Magh's Shishpal Vada, there are lots of things, not just in terms of story, but in terms of grammatical things, or even what we call Chitrakavya, like things like Sarvato Bhadra, Gomutrika, and this. I'm forgetting the names, but all of these things are there, and it's very interesting to know about them and read about them. But the thing is, there's lack of access regarding all these interesting things, or about various plays as well. I think Kavya is difficult to get into because like Mahakavya, especially because there are lots of things to talk about, there's lots of depth in it. But even simple plays like Mudra Rakshas is, I think, a very accessible play for people who have learned Sanskrit to an intermediate level. It is very quick paced as well, unlike the Mahakavyas. So I think creating awareness about the other aspects of Sanskrit to break the stereotype that it is just a puja part language or like something you pray in is very important to attract new people. And for that, I think one of the main improvements we need to do is in the syllabus, because I studied Sanskrit from 5th to 10th, and I can say that I had to do a lot of learning otherwise also to be able to understand various things, because even common things such as the lit lakar are not taught, which is actually very simple to learn, but that is not taught, but that is the base of many of the sentences and all the past tense we get in Sanskrit literature. Sannant is not taught, Nijant is not taught, which is like very like the basic parts, and if you don't know them, you'll not be able to understand most things. So I think a reform in that sense will make things more accessible, and once things are more accessible, people will go, because people have that instinct or have that drive to learn something new, but they don't have the access or the resources to do so. So I think that change will improve the knowledge about Sanskrit. Yes, 100%. I agree with you what you said just now. Actually, and that's the fact too. Yes, so यथा मया गृहकार्यम् उक्तमस्ति, कृपया सर्वेपि तद्विषये चिन्तयन्तु. If possible, we'll discuss, on the solutions of this. Otherwise, we'll have some other discussion in the next class. Okay, some other activities actually, not a discussion. Okay, so now we'll wind up. The time is over. So see you all in the next session, Sunday night Sanskrit Live, same link, same timing. धन्यवादः। Yes. Okay, सर्वेभ्यः धन्यवादाः, नमस्काराः, धन्यवादः महोदय। मिलामः, धन्यवादाः।